परब्रह्मावतरणः केशवक्लेशनाशनः भूमिभारावतरणो भक्तार्थाखिलमानसः सर्वभक्तनिरोधात्मा लीलानन्तनिरोधकृत् भूमिष्ठ परमानन्दो देवकी शुद्धिकारणम् वसुदेवज्ञाननिष्ठ समजीवनिवारकः सर्ववैराग्यकरण स्वलीलाधारशोधकः मायाज्ञापनकर्ता च शेषसंहारसंहृतिः भक्तक्लेशपरिज्ञाता तन्निवारणतत्परः आविष्टवसुदेवांशो देवकी गर्भभूषणं पूर्णतेजोमयपूर्ण कंसादृश्य प्रतापवान् विवेकज्ञानदाता च ब्रह्माद्यखिलसंस्तुतः सत्यो जगत्कल्पतरुर्नानारूपविमोहनः भक्तिमार्गप्रतिष्ठाता विद्वन्मोहप्रवर्तकः मूलकालगुणद्रष्टा नयनानन्दभाजनं वसुदेवसुखाब्धिश्च देवकीनयनावृतं पितृमातृस्तुतः पूर्व सर्ववृत्तान्तबोधकः गोकुलागतिलीलाप्त वसुदेवकरस्थितिः सर्वे सत्त्वप्रकटनो मायाव्यक्त्ययकारकः ज्ञानमोहितदुष्टेशः प्रपञ्चश्रुतिकारणं यशोदानन्दनो नन्द भाग्यभोगोकुलोत्सवः नन्दप्रियो नन्दसूनुरि यशोदायास्तनोदयः पूतना कुसुपयपाता मुग्धभावातिसुन्दरः सुन्दरी हृदयानन्दो गोपीमन्त्राभिमन्त्रितः गोपालाश्चर्यरसकृत् शकटासुरखण्डनः नन्दव्रजजनानन्दी नन्दभाग्यमहोदयः तृणावर्तवदुत्साहो यशोदाज्ञानविग्रह बलभद्रप्रियकृष्ण सङ्कर्षणसहायवान् रामानुजो वासुदेवो गोष्ठां